सत्यव्रतम सत्यपरम त्रिसत्यम सत्यस्य योनिम निहितं च सत्ये सत्यस्य सत्यमृत सत्यनेत्रम सत्यात्मकं त्वां शरणं प्रपन्नाः। सत्यात्मिका कौमुदी विमला सुवर्णवल्लरीव वार्तावली संस्कृतमलय मरुता विलसति इति ज्ञात्वा वार्तावली वृंद स्नेह रक्षकेभ्यः वीक्षकेभ्यः सुनील जोशी विहिताः प्रणति ततयः विलसन्तु तमाम्। वार्तावली वीक्षकाणां महतां तु धैर्यम् अविभाव्य वैभवमेव सुनील। तावद् अयं नीतीश भारद्वाजोऽहमपि वन्दे सादरं सर्वान्। सत्यमुक्तं नीतीश न्यायाधारा हि साधवः वार्तावली वीक्षकाः स्मदीयाः। पूर्वा भाद्रपद नक्षत्रज सुनील भद्रमुक्तं भवता। भाद्रपद मासेऽस्मिन् भद्रायन्ते उत्सवाः विविधाः। सत्यवचनं भवदीयम्। विघ्न विहंत्री विनायक चतुर्थी कृषक परिश्रम परो वैदिकोत्सवः नुआखाई जुहार ऋषि पंचमी श्री राधाष्टमी श्री वामन नवमी चेत्यादयः सप्ताहे अस्मिन् देशवासिभिः आमानिताः उत्सवाः। सत्यम् उत्सव प्रियभ्यस्तु भवति सर्वमेव समुत्साहपूर्णम्। महोत्सव प्रिय नीतीश ऋग्वेदेऽपि उक्तं धीरासः पदं कवयो नयन्ति इति। प्रिय वीक्षकाः शुभाषितमेकं साम्प्रतं तावत् भवतां हृदयोत्सवाय च इत्थम्। प्राप्नोति वै वित्तमसद्बलेन नित्युत्थानात् प्रज्ञया पौरुषेण न त्वेव सम्यक् लभते प्रशंसाम् न वृत्तमाप्नोति महाकुलानाम्। बेईमानी से, बराबर कोशिश से और चतुराई से कोई व्यक्ति धन तो प्राप्त कर सकता है, लेकिन वो सदाचार और उत्तम पुरुष को प्राप्त होने वाले आदर व सम्मान को प्राप्त नहीं कर सकता। Anyone can accumulate wealth through guile, persistent effort or intelligence, but not the honor which is achieved only through noble actions. सुभाषितं तु भवति प्रायशः आत्मज्ञान प्रवर्धयदेव। सुनील मन्ये इदमेव सत्यं ज्ञानमनन्तम् इति विशुद्धं परमं ब्रह्म प्रत्यपि प्रापयति इति। उचितमेव यतः आत्मज्ञानं तु तमोमणिः परं नीतीश बाह्य ज्ञानमपि नितान्तम् आवश्यकम्। अतः वार्तावली कथा कल्लोलिन्य इमाः प्रवाहि वार्ताः अधिविश्वात् संकलय्य प्रस्तूयन्ते अस्माभिः इत्थम्। प्रधानमंत्री नरेंद्र मोदी प्रावोचत् यत् प्रशासनं देशे रक्षोपकरणानां विनिर्माणकार्यं संवर्धयितुं वर्तते प्रतिबद्धम्। प्रधानमन्त्रिणा स्पष्टीकृतं यत् आत्मनिर्भर भारत अभियानेन मित्रदेशेभ्यः रक्षापरापूर्तिक्रमे अनेन साहाय्यम् अवाप्स्यते। सहैव रक्षोपकरणेषु आयातप्रतिबन्धकारणात् गृहोद्योगोऽपि साहाय्येन सम्भवेत् समन्वितीभूतः। शताधिकै शिक्षाविद्भिः प्रधानमन्त्रिणे मोदिने अभियान्त्रिकीय संयुक्त प्रवेश परीक्षा चिकित्सकीय राष्ट्रिय पात्रता प्रवेश परीक्षा इत्यनयोः आयोजनं समर्थयितुं पत्रं विलिखितम्। एतयोः द्वयोः परीक्षयोः कृते 17 लक्षाधिकैः अभ्यर्थिभिः अन्तर्जालमाध्यमेन प्रवेशानुमतिपत्राणि सन्ति स्वीकृतानि। राष्ट्रिय क्रीडा दिवसावसरे क्रीडा जगति विशेष योग प्रदातृभ्यः क्रीडकेभ्यः क्रीडा पुरस्कार रूप सम्मानः प्राप्तः। राष्ट्रपतिना रामनाथ कोविन्देन दिल्ल्यां मध्यन्तर्जालीय कार्यक्रमे राष्ट्रिय खेल पुरस्कारैः क्रीडकाः सम्मानिताः। गतवर्षे पुलवामायां केन्द्रीयारक्षितारक्षिबलीय दले दुरापादिते आतङ्क्याक्रमणमालक्ष्य राष्ट्रियान्वीक्षणाभिकरणेन आरोपपत्रमस्ति प्रस्तुतम्। आतङ्कि गुल्मस्य जैश ए मोहम्मद इत्यस्य प्रमुखं मसूद अजहरं समेत्य 49 आतङ्किनां विरुद्धमिदं प्रस्तुतं वर्तते आरोपपत्रम्। कांग्रेस दलस्य कार्यसमिति समुपवेशने दलीय नेतृत्वमालक्ष्य पुनरेकवारं प्रश्नचिह्नोपस्थापनम् उदभवत्। उपवेशनात् प्राक् दलस्य 23 वरिष्ठनेतृभिः सोनिया गान्धिमुद्दिश्य पत्रविलेखनपूर्वकं दले नेतृत्वावश्यकता सबलं प्रतिपादिता। महाराष्ट्र राज्यस्य रायगढ़ जनपदस्य महाड जनपदे क्षतिग्रस्ते एकस्मिन् भवने प्रायः 10 जनाः मृत्युमुपगताः। 60 अधिकजनाः ससुरक्षं विमोचिताः। राष्ट्रपति प्रधानमन्त्रिभ्यां दुर्घटनामिमाम् आलक्ष्य
दुःखं प्रकटितम्। पंजाब नेशनल बैंक प्रवञ्चना प्रकरणे आरोपिणो नीरव मोदिनः भार्याम् एमी मोदिनं विरुध्य रेड कॉर्नर इति अन्ताराष्ट्रव्यापी सूचना प्रसारितं गता। जापानदेशीयः प्रधानमन्त्री शिंजो आबेः स्वीयपदात् त्यागपत्रं प्रादात्। अमुना हि अस्वस्थताकारणात् प्रधानमन्त्रिपदात् त्यागपत्रं प्रदत्तम्। असौ गतकतिपयदिवसेभ्यः स्वास्थ्यसमस्यां सम्मुखीकरोति। संयुक्तराज्यामेरिकायां रिपब्लिकन पार्टी इति दलस्य राष्ट्रपतिपदप्रत्याशिना डोनाल्ड ट्रम्प इत्यमुना आधिकारिकरूपेण राष्ट्रपतिपदव्यै नामाङ्कनं प्रपूरितम्। ट्रम्प इत्यनेन साकम् उपराष्ट्रपतिपदप्रत्याशित्वेन माइक पेन्स इत्यसौ भविष्यति। ईरान देशेन अन्ताराष्ट्रिय परमाणुर्जाभिकरणेन साकं कतिपयमासेभ्यः प्रवर्तमानम् अवरोधं समाप्य स्वीय संदिग्ध परमाणुस्थलद्वयस्य निरीक्षणाय अनुमतिः प्रदत्ता। अनेन हि संयुक्तराज्यामेरिका द्वारा पुनः स्थापित प्रतिबन्धकारणेन तेहराने समभिवर्धित राजनीतिपरा पीडः किञ्चिन् न्यूनायते इत्याकल्यते। अयि प्रिय दर्शकाः, सुखप्रदवृत्तमिदं यत् भारतीय संस्कृतेः कीर्तिचूडामणिः अभिवादन शैली अधिविश्वं प्रेरयति सर्वान् कोरोना संक्रमणारम्भकालतः एव। नीतिश भव्या भारत भूमिरत्र सततं देवैः कृपा वर्षिता, धन्या धर्म धुरन्धरिर्धृतधरा तेजस्वी समराङ्गणैः। सत्यं सुनील, सेव्या सर्वजनैः स्वधर्म निरतैर्ज्ञात्यादिभेदं विना पुण्यायामिह लभ्यते हि जननं पुण्योघपूर्णैर्जनैः। नीतिश अभिवादन पुरस्सरं नमस्करणं तु वस्तुतः सनातन भारत रीतिरूपं यद् बुद्धिं वृद्धिं समृद्धिं किं वा वितनोति चित्तशुद्धिमपि सर्वतः। परापर विवेकिनः प्रिय दर्शकाः, संस्कृति शिखर विराजितस्य भारतस्य अभिवादन परम्परामनुसरन्ति विविध राष्ट्राध्यक्षाः अधुना किमुत्सुकाः भवन्तः अधिकं ज्ञातुं? तर्हि पश्यन्तु इमं वृत्तविशेषम्। विश्वस्य सामर्थ्ययुतस्य देशद्वयस्य राष्ट्राध्यक्षयोः चित्राणि इदं प्रतिपादयन्ति प्रमाणयन्ति च यत् अस्माकीना भारतीया नमस्ते इत्येषा अभिवादन परम्परा कथं विश्वजनीन स्वरूपं समवाप्ता इति। तत्रैव जर्मनी देशीया राष्ट्राध्यक्षा एंजेला मर्केल, फ्रांस देशीयः राष्ट्रपतिः इमैनुअल मैक्रोंश्च कोरोना विषाणु संबद्ध यात्रा प्रतिबंधन चर्चायै यदा मिलितवन्तौ तदा तयोर्मितः सत्कारख्यापनाय नमस्ते इति हस्त मुद्रा प्रदर्शन पूर्वकम् अभिवादनं विहितम्। यद्यपि इमैनुअल मैक्रों इत्यनेन मार्च मासारम्भे पेरिस स्थिते एलिसी पैलेस इत्यत्र स्पेन देशस्य राज्ञः फिलिप इत्यस्य सम्राज्ञ्याः लेटिजिया इत्यस्याश्च स्वागताभिनन्दनं स्वकीय पाणिद्वयस्य योजनापूर्वकं नमस्ते इत्येतद्द्वारैव विहितमासीत्। कोरोना विषाणु संक्रमणं निध्याय कृत्स्नमपि विश्वम् अभिवादनस्य नमस्ते इति भारतीय सांस्कृतिं पुरातनीं शैलीं आत्मसात् कुरुते। पूरी दुनिया आजकल नमस्ते की आदत डाल रही है। मैं समझता ये उत्तम समय है, नमस्ते करके ही एक दूसरे को ग्रीट करना चाहिए। अत्रान्तरे यदा मार्च मासे एकस्मिन् वार्ताहर सम्मेलने पत्रकारैः असौ राष्ट्रपतिः ट्रम्पः पृष्टो यत् तेन वाशिंगटन नगरे समनुष्ठिते उपवेशने आयरलैंड देशीयस्य प्रधानमन्त्रिणः लियो वराडकर इत्यस्य अभिवादनम् अभिनन्दनं च कथं कृतं तदुत्तरे द्वाभ्यामपि नमस्ते इति हस्तमुद्रा प्रदर्शिता आसीत्। इस्राएल देशस्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहु इत्यनेन स्वकीये देशे अभिवादनस्य भारतीय शैल्याः प्रशंसापूर्वकं जनाश्चापि तदनुकरणाय अध्यर्थिताः। सामान्यतया पाश्चात्यदेशानां नेतारः अभिवादनसमये हस्तमेलनम्, आलिङ्गनं, मुखकपोलचुम्बनं च कुर्वन्ति, परञ्च कोरोना संक्रमणं निध्याय एतैः नैजीम् अभिवादन परम्परां पराकृत्य भारतीय संस्कृति संयुतं नमस्ते इति अभिवादनं सुतरां मतितराम् आचर्यते। वार्तावल्यै सुनील जोशी।
अहो सन्नीतिं बोधयन्ति सकलजनहितं साधयन्ति सज्जनान् सन्तोषयन्ति भारत हर्षवर्षं प्रबोधयन्ति इयं सनातनी अभिवादनक्रिया। सत्यं नीतिशो भारत भूमौ सनातन संस्कृतिं वीक्षतु भारत भारती पुत्रः शास्त्रवादेषु शंकरायते काव्यबन्धे कालिदासायते सुपद्यगाने त्यागराजायते समग्रतस्तु प्रसृतेऽपि चाक्रिके शोके भूः अत्रत्या स्वयं स्वर्गायते इति तु नास्ति विप्रतिपत्तिः। सम्यगुक्तं भवद्भिः सुनील। भारतीयं ज्ञान विज्ञान वैभवक्रमे स्मरामि यत् अध्यात्मशिखरारूढस्य स्वामिनः चिन्मयानन्दस्य स्मृतौ वर्तते एकः विश्वविद्यालयः यो हि पाठ्यक्रमादिक्रमे भारत भारतीं तु नवस्वरूपे एव सुदृढतया साधयति। चिन्मय विश्वविद्यालयस्य इयमेव वर्तते विशेषता। हृदयनेदिष्ठाः प्रेष्ठाः ज्येष्ठाः श्रेष्ठाश्च दर्शकाः पश्यन्तु विश्वविद्यालयस्य अस्य संस्थापककुलपतेः प्रोफेसर बी महादेवन वर्येण सह साधितं पूर्वप्रसारित साक्षात्कारक्रमं पुनरप्यद्य। वार्तावल्याः साक्षात्कारसरण्याम् अद्य आचार्य बी महादेवन वर्यः समागतः। आचार्य भवतां स्वागतं वर्तते। भवान् तत्र प्रौद्योगिकी क्षेत्रतः पुनश्च प्रबन्धनक्षेत्रतः सम्प्रति संस्कृतक्षेत्रतः अपि। तर्हि एतेषु क्षेत्रेषु क्रमिकप्रवृत्तिः कथं जाता भवदीया? प्रथमतया मम प्रवेशः प्रबन्धकशास्त्रे एव अभवत्। किमर्थम् इत्युक्ते अहं BE इति वदन्ति बैचलर् आफ् इंजिनियरिंग पदवीं स्वीकृत्य अनन्तरं मम मनसि आसीत् प्रबन्धकशास्त्रे किमपि करणीयमिति। तस्मात् मैनेज्मेंट विषये इतोपि अधिकम् अध्ययनं कृत्वा संशोधनमपि प्रबन्धकक्षेत्रे एव मया कृतं। तदेव मम प्रथमः प्रवेशः। द्वितीयः तु संस्कृतक्षेत्रे। द्वितीय इत्युक्ते मम अत्यधिकतया संस्कृतज्ञानं न आसीत्। संस्कृतक्षेत्रे कदापि प्रवेशः अपि न आसीत्। यदा अहं संशोधनं कुर्वन् आसम् IIT मद्रास् मध्ये तदा संस्कृतभारत्याः सम्पर्कः अभवत्। तत्र संस्कृतक्षेत्रे किं कुर्वन्ति इति मम मनसि किं वा अत्र कुर्वन्ति इति वयं पश्यामः इति तादृशदृष्ट्या अहं गतवान्। परन्तु 10 दिनेषु संस्कृतभाषायाः मम मनसि या कल्पना आसीत् तत्सर्वं दूरीकृता अभवत्। अन्यथा मम मनसि चिन्तना अभवत् संस्कृतभाषा अति सुलभा उत्तमा भाषा। भारतीयसंस्कृत्याः विषयाः सर्वे संस्कृतभाषाद्वारा एव प्राप्तुं शक्नुमः इति स्पष्टतया मया ज्ञातं। तादृशमेव मम संस्कृतप्रवेशः अभवत्। तत्र विविधक्षेत्रसम्बद्धाः ये वर्तन्ते प्रतिष्ठापूर्णाः जनाः तेपि श्रीमद्भगवद्गीतां प्रेरणागारत्वेन वदन्ति। तर्हि भगवद्गीतायां प्रबन्धकौशलमपि प्राप्तुं शक्यते? अत्यधिकमस्ति। तत्र भगवद्गीतायां भिन्नभिन्नविषयाः चर्चाः अभवत्। तथापि मूल उद्देशः तु एतस्य अर्जुनस्य विषादस्य अपाकरणीयम् इति। इत्युक्ते प्रबन्धकक्षेत्रे तादृशविषयाः अत्यधिकाः सन्ति इति कारणेन प्रबन्धकक्षेत्रे भगवद्गीतायाः उपयोगः भवति इति मम अभिप्रायः आसीत्। तेन दृष्ट्या एव अहम् एतत् सर्वं किञ्चित् अन्वेषणमपि कृतवान्। तत्र लीडर्शिप् विषये यदि वयं वदामः, मोटिवेशन् विषये वदामः, अन्यत् भिन्नभिन्नविषयाः सन्ति, सर्वं तत्र अस्ति इति मया इदानीं सम्यक् ज्ञातं। तस्मात् प्रबन्धकक्षेत्रे भगवद्गीतायाः अतीव प्रयोजनं भवति। तत्र भिन्नभिन्नविषयाः विशेषतया अस्माभिः उपयुज्य तस्य फलमपि प्राप्तुम् अवकाशः लभ्यते एव। प्रशासनस्य विविधपरामर्शदातृसमितिषु अपि भवतः समादृता स्थितिः वर्तते। तत्र संस्कृतसम्बद्धाः विशिष्टाः तत्र विरोधिन्यः परिस्थितयः अपि भवेयुः, भवता अनुभूताः अपि स्युः। तत्र तासां स्थितीनाम् अपाकरणाय के विशिष्टपरामर्शाः परिपालनीयाः? तेषां मनसि संस्कृतस्य तथा संस्कृत्याः कीदृशस्य दृष्टिः अस्ति, कीदृशस्य पर्स्पेक्टिव् इति वदन्ति, तत्रैव परिवर्तनीयः भवितव्यमस्ति। यदा
चतुष्टयं पूर्वं मया उक्तम् अहं संस्कृत भगवद्गीताम् उपयुज्य प्रबन्धक छात्राणाम् एकम् एक्टिव् कोर्स् करिष्यामि इति तदा एतादृशस्य कल्पना आसीत् जनानां मनसि एतत् यदि अहं स्पष्टीकृत्य कोर्स् औट्लैन् इत्यादिकं विस्तरेण उल्लेख्य एतत् वयं प्रदर्शयामः सर्वे बहु प्रोत्साहेन तस्य अङ्गीकारं कृतवन्तः तस्मात् तत्र दृष्टिपरिवर्तनस्य प्रयत्नः आवश्यकः विद्यया रक्षिता संस्कृतिः सदा संस्कृतेर्मानवाः संस्कृताः भूरिदाः इति समुद्घोषोऽयं वर्तते चिन्मयविश्वविद्यालयस्य कुलपतिरपि भवान् यत्रत्यः वस्तुतः तत्र विश्वविद्यालयस्य अस्य समुद्घोषस्य तत्र कीदृक् विशिष्टं लक्ष्यं वर्तते यदि भारतदेशे वयं पश्यामः तत्र विश्वविद्यालयाः द्विधाः भवन्ति एकः अस्मत्सदृशाः AIM IIT मेडिकल कॉलेज अस्ति इंजीनियरिंग कॉलेज अस्ति नूतनः एते सर्वे आधुनिक क्षेत्रे उद्योगप्राप्त्यर्थं किम् आवश्यकं केवलं तत् पाठयन्ति एतत् तु एकः गणः अस्ति अन्यः गणः एतत् रैट् एक्स्ट्रीम् अत्र वामभागे वयं स्थापयामः दक्षिणभागे यदि वयं पश्यामः तत्र संस्कृतविश्वविद्यालयः इति वक्तुं शक्नुमः इत्युक्ते तत्र संस्कृत्याः विषये घोषयन्ति पाठयन्ति संशोधनम् इत्यादि कुर्वन्ति परन्तु ये छात्राः ततः उत्तीर्णाः भवन्ति तेषां सामाजिके सहजतया अन्यक्षेत्रे कार्यं कर्तुम् अवकाशः न परिकल्पितः अस्ति मेन् स्ट्रीमिङ्ग् इति वदन्ति आङ्ग्लभाषायां मेन् स्ट्रीम् कर्तुं बहु कष्टं भवति तस्मात् अस्मिन् विश्वविद्यालये संस्कृतछात्राणां भारतीय संस्कृत तथा संस्कृतिविषये उत्तमरीत्या अस्माभिः शिक्षणं दातव्यं युगपत् आधुनिक भिन्नभिन्नक्षेत्रेषु तेषां सहजतया उद्योगप्राप्त्यर्थं तदर्थं कीदृशस्य कौशलम् आवश्यकं तत्सर्वम् अस्माभिः तत्र अपि करणीयमिति एकः अंशः द्वितीयः अंशः अत्र चिन्मयानन्दजी महाराज तैः वारं वारम् उक्तमस्ति we should connect pandit to public इति वदन्ति east to west connect science to spirituality इति बहुधा तैः उक्तमस्ति द्वयोः सामञ्जस्यं तस्य मध्ये अस्माभिः आगन्तव्यमस्ति वस्तुतः भवान् संस्कृतभारती संस्कृतसंवर्धनप्रतिष्ठानादि संस्थाभिरपि सम्बद्धः तत्र आसां संस्थानां वर्तते संस्कृतक्षेत्रे कियत् प्रासङ्गिकत्वं मम इदानीम् अहं भवतः सह किञ्चित् संस्कृते सम्भाषणं करिष्यामि इति एतस्य मुख्यकारणः संस्कृतभारती एव अहं संस्कृतज्ञः न आसम् संस्कृतप्रवेशः अपि न अभवत् इत्युक्ते किमर्थम् एतद् वदामि इत्युक्ते संस्कृतं संस्कृति इति विषयद्वयमस्ति संस्कृति वस्तु इति यदि वयं वदामः संस्कृतं तस्य पात्रम् इति अस्माभिः वक्तव्यं पात्रस्य रक्षणं विना वस्तोः रक्षणं न भवति तस्मात् संस्कृतभारती संस्थानस्य मुख्य उद्देशः पात्रस्य पोषणं वयं कुर्मः एवं भाषायाः ज्ञानं भाषायाः विषये अस्माभिः मनसि अन्यथा ये कल्पना अस्ति एतत् सर्वं निवारणीयं संस्कृतामृता संस्कृता कठिना इत्यादि एतत् सर्वं यदि वयं निष्कासयामः ते स्वयं प्रयत्नं कृत्वा संस्कृतस्य उपयोगं संस्कृतस्य अग्रे गन्तुमपि अधिप्रोत्साहेन अग्रे गच्छन्ति इति मम अभिप्रायः तादृशस्य कार्यं ते कुर्वन्तः इति मम अभिप्रायः महोदय दूरदर्शनकेन्द्रं प्रति समागमनाय पुनश्च साक्षात्कारप्रदानाय वस्तुतः बहवो धन्यवादाः भवत्कृते व्याहरामि अहो प्रौद्योगिकी प्रबंधन विशारदो असौ कियान् संस्कृत भाषा प्रवीणः यो हि अस्मान् प्रेरयति नियोजयति च शारदा भाषां शास्त्रान्तर वैशारद्यं चाधिगन्तुम् निश्चयेन नीतीश वीणां संवादयन्ती समवतु जगतिं शारदाम्बा मदीयाम्बा प्रीतिप्रदायकाः दर्शकाः प्रख्यातो युवाभिनेतुः सुशांत सिंह राजपूतस्य अप्रीतिकरो वृत्तान्तेन तु संतप्ताः वयम् अथ सर्वेपि। मित्र पुमान् पुमांसं परिपातु जगति परं दुःखदलं तु विस्मारयदिव प्रतिभाति मे यशोगरीयः तस्य चलचित्राभिनेतुः। अयि भावुकाः सहृदयाः
जानन्त्येव भवन्तः यद् घटितं वृत्तं सर्वं परं भावाञ्जलिपुरस्सरं सुशान्ताभिनय कौशलयात्रां संस्कृतीकृत्य प्रस्तुमो वयमप्यद्य। भारतीय चलचित्र जगतः प्रथिताभिनेतुः सुशांत सिंह राजपूतस्य जीवनवृत्तम् अवर्तत अतीव प्रेरणास्पदम्। हाय गाइस, 2 दिन पुराना स्टार्टअप है मेरा। ऑफिस बड़ा नहीं है लेकिन सपने बहुत बड़े हैं। साथ दोगे? इससे कहता है लाइफ को नहीं, तेरे लौटों की खुशबू से लाख गुना बेहतर। सच्चे दोस्त वही होते हैं जो अच्छे वक्त में आपकी बजाते हैं, और जब मुश्किल वक्त आता है तो वही छिछोरे आपके दरवाजे पर खड़े नजर आते हैं। यद्यपि अल्पवयोवधिकस्य अस्याभिनेतुः चलचित्र जगद्यात्रा आसीत् 7 वर्षात्मिकी एव, तथापि अल्पकालेऽस्मिन्नेव सुशान्तः कोट्यधिकानां दर्शकवृन्दानां मनोमन्दिरे समर्जितवान् अभूतपूर्वं स्वीयस्थानम्। इंडिया गेट राइट एंड कैन प्ले स्टैंड अप। Myself over. आप सिटी? No, thank you. No? English. गतशताब्दस्य 86तमे वर्षे बिहारराज्यस्य पटनानगरे लब्धजन्मासौ सामान्यपृष्ठभूमिपोषितः सुशान्तः स्वीयकौशलबलेन भारतीयचलच्चित्रजगद्यात्रां समपादयत्। अभिनयेच्छुकः सुशान्तः स्वीयम् अभियान्त्रिकीयं शैक्षिकं जीवनं परित्यज्य स्वीयाभिनयकौशलं प्रदर्शयितुं मायानगरीत्वेन विख्यापितायां मुम्बय्यां चलचित्रधारावाहिकार्यक्रमेषु स्वीयम् अभिनयकौशलं समारब्धवान्। 2008 किस देश में है मेरा दिल इति धारावाहिकद्वारा सुशान्तः स्वीयाभिनयजीवनं प्रारभत। किन्तु वस्तुतोऽसौ पवित्र रिश्ता इति पारिवारिक धारावाहिकार्यक्रमद्वारा आप्तवान् ख्यातिं विशिष्टाम्। परम् इदं तु आसीत् प्रारम्भमात्रम् इवैव। अस्य शताब्दस्य 13 वर्षे काइपो चे इत्याख्यचलचित्रद्वारा भारतीयचलचित्रजगति स्वीयम् अभिनयपदक्षेपम् उपास्थापयत्। तू बड़ा पॉलिटिशियन बन गया तो इतने पार का करेगा क्या? तेरे नाम की स्पोर्ट्स एकेडमी जरूर खोलूंगा। अस्मिन् चलचित्रे तदीयाभिनयकौशलम् आप्तवत् भृशं समभिनन्दनम्। फ्रेंडशिप नहीं करनी चाहिए तुमसे, तो ना ही भाई बनना है। जो है साहब बता रहा हूँ, अट्रैक्शन है और बहुत तेज वाला अट्रैक्शन है कंट्रोल के बाहर। तस्य द्वितीयं चलचित्रमासीत् शुद्ध देशी रोमांस इत्याख्यम्, यस्मिन् हि असौ श्रृंगारपराभिनयं न्यभालयत्। सर आप बोलेंगे तो आज ओपन करें, अगला मैच में देखेंगे। सर वीक टीम के साथ स्कोर करके क्या मिलेगा? हम इस लड़के को जानते हैं, महेंद्र सिंह धोनी। स्ट्राइक हम लेंगे, तुम रन आउट मत करवा देना बस। सुशान्तस्य जीवने महत्वपूर्णः कालः तदा समायातः यदा असौ भारतीय क्रिकेट दलस्य पूर्वनायकं महेंद्र सिंह धोनी इत्यमुम् आलक्ष्य विनिर्मिते MS धोनी द अनटोल्ड स्टोरी इत्याख्ये चलचित्रे विहितवान् प्रशस्याभिनयम्। अस्मिन् चलचित्रे दर्शकैः तदभिनयकौशल्यं भृशं प्रशंसितम्। उच्यतेऽपि यद् धोनी प्रशंसकाः चलचित्रगृहेषु सम्प्रविष्टाः परं सुशान्तस्य प्रशंसकत्वेन बहिरागताः आसन् इति। अवधेयास्पदं तथ्यमिदं यत् यद्यपि तदर्थम् अयम् अभिनयः समाह्वानात्मकः आसीत्, तथापि सुशान्तः स्वीयाभिनयकौशलप्रदर्शनद्वारा समग्रमपि अभिनयम् एतत् चलचित्रीयं सरलीकृतवान्। क्रीडाजगत्यपि जनैः तस्य अभिनयरीतिरभिनन्दिता। पहली बार ना शिव कोई तेरे टक्कर की मिली। मुझे फक्र है तेरी चॉइस। मुझे फक्र है तेरी चॉइस। एतदनन्तरं सुशान्तेन केदारनाथ राबता सदृश प्रभावशाली चलचित्रेषु अभिनीतम्। पता नहीं क्या जादू है कॉलेज लाइफ में। गतवर्षे छिछोरे इत्येतस्मिन्नपि चलचित्रे अभिनयार्थं सुशान्तः सर्वतोऽभिभवत् वर्धापितः। अस्मिन् अभिनये असौ व्यज्ञापयत् यत् जीवने समस्यायाः समाधानं तु आत्महत्या नैवास्ति। आने तूने शुरू किया, खत्म हम सब साथ में मिलके करेंगे।
सर्वदा मुक्तहृदयको मुक्तवाण्यलङ्कृतोऽसौ स्वयं नैकप्रश्नान् प्रास्थापयत् पुरस्सरम् येषां प्रत्युत्तराणि तु केवलं प्रतीक्षन्त एव। भवतु नाम प्रश्नोत्तरकलकलसङ्कुलं परं वयं तु समर्पयामस्तस्मै श्रेष्ठाभिनेत्रे सुशान्ताय श्रद्धान्वितं स्मरणाञ्जलिम्। रजा तौसिफ विहितेन नारायणदत्तमिश्रस्वरेण चान्वितं वार्तावलिवृत्तं डीडी न्यूज़। जन्म कब लेना है और मरना कब है हम डिसाइड नहीं कर सकते, पर कैसे जीना है वो हम डिसाइड कर सकते हैं। सर्वदा अविस्मरणीयतां गतः सुशान्तः यद्यपि गतः चलचित्रीयं जगत् परित्यज्य परं स्वीयाभिनय कीर्त्या संगीत संसारे संसरणशील दर्शक वृन्दीय प्रेम्णा च असौ न त्यक्तुं शक्यते कदापि विस्मारणाय। सत्यमुच्यते नीतीश दर्शकाः संसारः यस्मैचित् कस्मैचित् आहोस्वित् कस्यैचित् परित्यक्तुं न योग्यः इति शिक्षयति सर्वदा संस्कृतम्। अस्मदीयमिदं स्पर्धा गीतमपि। एतस्यैव परामर्शप्रदस्य गीतस्य सम्पूर्णं यथाशुद्धं चानुवादम् अस्य मासस्य 31 दिनाङ्कं यावत् यथाशीघ्रं प्रेषयन्तु। गीतानुवादस्पर्धायां कः स्यात् विजेता इत्युद्घोषयिष्यते निर्णायकदलमत पुरस्सरम् अग्रिममासस्य 5 दिनाङ्के। सम्प्रति दर्शक प्रेषित प्रतिक्रिया पठनक्रमः अस्मदीयो दर्शकः विगताङ्कं वीक्ष्य ब्रूते यत् दर्शक प्रेषित संदेशैः नूनमवाप्यते उत्साह अधिकाधिकः। एवमेव प्रेरयन्तु अस्मान् सदा भवन्तः। दर्शकाः जानन्ति एव भवन्तः यद् विनायकं वन्दन्ते साम्प्रतं विनयशीलाः जनाः। तर्हि कार्यक्रमान्ते संस्कृतिकृतां कन्यया सूर्यगायत्र्या प्रगीतां विनायकस्तुतिमेव संश्राव्य पुनरागमनाय प्रयामो वयम्। तावद् विनायकं सदैव संस्मर्य अविस्मार्य आहोस्विद्धूलिसाच्च विधाय विघ्नोपजनितं शताधिकदलं भवन्तु संस्थिताः विनीताः भवन्तः। नमो नमः। गजवदना गणनाथ प्रभो गजवदना गणनाथ प्रभो संकटहरणा भवभयहरणा संकटहरणा भवभयहरणा वेदविधायकमोदकहस्ता वेदविधायकमोदकहस्ता विद्यादायक हे मम बन्धो विद्यादायक हे मम बन्धो गजवदना गणनाथ प्रभो